श्रीमन्महागणाधिपतये नमः। सर्वेभ्यो नमो नमः। अहमस्मि घनश्याम शर्मा, व्याख्याता, राजकीय शास्त्री संस्कृत महाविद्यालय कुंड गेट सावर, अजय मेरु मंडलांतर्गते। अद्य वयं शास्त्री द्वितीय वर्षस्य साहित्य द्वितीय प्रश्नपत्रस्य अंतर्गत समाविष्टं काव्यपुस्तकं शिशुपालवधस्य प्रथम सर्गस्य कविः महाकवि माघस्य परिचयं, तस्य वैशिष्ट्यं, तस्य स्थितिकाल अस्मिन् विषये विस्तरेण चर्चाः करिष्यामः। एवं च महाकवि माघस्य विषये एकाः प्रसिद्धाः सूक्तिः अस्ति। माघे सन्ति त्रयो गुणाः। एषा सूक्तिः प्रश्नपत्रे अपि समागच्छति। अस्मिन् विस्तरेण निबन्धः लेख्यः अथवा अस्य आशयोः विशदीक्रियताम्। अस्मिन् विषये अद्य अहं भवतां विस्तरेण वक्ष्यामि। महाकवि माघ संस्कृत साहित्यस्य काव्यकारेषु अस्य महाकवेः उत्कृष्टं स्थानम् आसीत्। एष एव उक्तिः प्रसिद्धाः। अस्याः प्रसिद्धेः कारणम् अस्य कविना अनेन कविना विरचितस्य शिशुपालवध महाकाव्यस्य संस्कृतसाहित्ये बृहत्त्रयी काव्येषु विशिष्टं स्थानम् अस्ति। बृहत्त्रयी अंतर्गत अस्य महाकवेः शिशुपालवधं, किरातार्जुनीयम् एवं च नेषधीयचरितम् एतत् काव्यत्रयम् अस्ति। राजस्थान प्रान्तस्य संस्कृतकाव्यकारेषु माघस्य आद्यस्थानम् अस्ति। यतो हि भारतस्य प्रसिद्धसम्राट् श्रीहर्षवर्धनस्य उपरान्ते संस्कृतसाहित्यस्य ह्रासोन्मुखी कालः आसीत्। अस्मिन् काले अस्य महाकवेः कवित्वं सर्वोत्तमं निर्दिष्टं कर्तुं शक्यते। शिशुपालवधस्य विषये एषः ग्रन्थः स्वपरवर्तिषु काव्यानां पथप्रदर्शकः आसीत्। एतत् दृष्ट्या अपि माघस्य महत्त्वं सर्वातिशायि वर्तते। माघकाव्ये पर्याप्तं कृत्रिमता अलङ्कृतकाव्यशैलेः गुणताङ्गतः। अस्य स्पष्टं प्रमाणं शिशुपालवधस्य विलासता चित्रण उद्दीपकरूपे प्रस्तुतं। भोजप्रबन्धस्य किंवदन्तीषु अपि तस्य दानशीलता असाधारण वैदुष्यं प्रकट्यते। यद्यपि महाकवि माघस्य जन्मस्थान विषये निश्चितरूपेण कथयितुं न शक्यते, परम् अस्य महाकवेः कर्मक्षेत्र राजस्थानस्य जालोर मंडलांतर्गते भीनमाल नामक नगरं विद्वांसः मन्यते। यतो हि मेरुत्तुङ्गाचार्येण अपि प्रबन्धचिन्तामणि प्रभावकचरित्रादिषु ग्रन्थेषु स्पष्टं निर्दिष्टम् अस्ति। मालनगरं वर्तमान एव भीनमालनगर एव अस्ति। यह तस्मिन् काले गुर्जरात सीमा समीपे एव आसीत्। माघस्य कर्मस्थली भीनमालनगरस्य उल्लेखः शिशुपालवधस्य काचित्सु हस्तलिखितेषु पाण्डुलिपिषु मध्ये अपि एवमेव प्राप्यते। इति श्री भीनमालवास्तव्य दत्तकसूनो महावैयाकरणस्य माघस्य क्रतौ शिशुपालवधं
महाकाव्ये इति तत्र उल्लिखितम्। एतेन एतत् उद्घोष्यते यत् भिन्नमाल एव तथा श्रीमाल नामानौ उभो अपि अभिन्नो नगरो एव आस्ताम् इति। एवमेव एषः महाकवि भीनमाल नगर जालोल मंडलांतर्गतस्य भीनमाल नगरस्य वास्तव्य आसीत्। भोज प्रबंधांतर्गतः एषः महाकवि भोजराजस्य समकालीन आसीत्। यतो हि भोज प्रबंधे माघस्य विषये एषा किंवदन्ती प्राप्ताः अस्ति। एकवारं माघः स्वीय संपूर्ण संपत्ति दानेन दत्तम्। निर्धन स्थितेः विषये एकश्लोकस्य रचना महाकविना कृतं तथा स्वपत्न्या सह राज्ञभोजस्य समीपे सभायां प्रेषितः। एषः श्लोकः एवमेव आसीत्। कुमुदवनमपश्री श्रीमदोम्भोजखण्डं त्यजति मुदमुलूक प्रीतिमांश्चक्रवाक उदयमहिमरश्मिर्याति शीतांशुरस्तम् अत विधिलसितानां हि विचित्रो विपाक। यदा राजसभायाम् एषः श्लोकः पठितं सभासदि श्रुतं तदा भोजराज अतीव प्रसन्नो अभूत्। तेन माघपत्नीं बहूनि धनानि दत्त्वा प्रेषयामासः। यदा माघपत्नी मार्गे गमनशीला आसीत् तदा याचक माघस्य दानशीलतां प्रशंसाम् अकुर्वन् याचनां कृतवान्। तया सम्पूर्णं धनराशि याचकानां दत्तवती एषः उल्लेखः अस्ति। अतः एषः महाकवि भोजस्य समकालीन आसीत्। महाकवि माघस्य एका एव रचना शिशुपालवध इति प्राप्यते। शिशुपालवध विषये एकः प्रसिद्धः श्लोकः मल्लिनाथेन उल्लिखितं। तत्र एकश्लोकी शिशुपालः इति। नेतास्मिन् यदुनन्दन स भगवान् वीरप्रधानो रस इन्द्रप्रस्थगमाद्युपाय विषयश्चेद्यावसानं फलम् धन्यो माघकविर्वयन्तु कृतिनः तत्सूक्तिसंवेदनात्। अस्य कथा महाभारतस्य सभापर्व अंतर्गत प्राप्यते। एवं च एषः घटनाप्रधान काव्यम् अस्ति। हस्तिनापुर मध्ये युधिष्ठिरस्य राजसूययज्ञे अवसरे भगवता श्रीकृष्णेन कृतं शिशुपालस्य वधम् अस्मिन् महाकाव्ये 20 सर्गेषु तत्र उल्लिखितं वर्णितम्। अस्य नायकः भगवान् श्रीकृष्णः यदुनन्दनः वर्तते अस्ति। एतत् वीररसप्रधान महाकाव्यम् अस्ति। इंद्रप्रस्थ हस्तिनापुर प्रति गमनं शिशुपालस्य वधम् अस्य प्रयोजनं फलम् अस्ति इति।
एक श्लोके शिशुपालवधम् इति अत्र शिशुपालस्य वधं वर्णितम् एतदेव अस्य कथानकम् इति। पुनः महाकवि विषये एषा सूक्ति प्रसिद्धा वर्तते यत् उपमा कालिदासस्य पारवे अर्थगौरवं दण्डेन पदलालित्यं मागे सन्ति त्रयो गुणा। महाकवि मागस्य पदलालित्यम् अस्ति। कालिदासस्य उपमा प्रसिद्धाः, पार्वे कवेः अर्थगौरवं प्रसिद्धं, महाकविदण्डिनः पदलालित्यं प्रसिद्धं वर्तते। परम् अत्र अस्मिन् महाकवि काव्य अन्तर्गते एते त्रयो गुणाः प्रसिद्धाः सन्ति। अर्थात् अत्र उपमाया वैशिष्ट्यं, तत्पश्चात् अर्थगौरवम् एवं दण्डी इव पदलालित्यम् एते त्रयो गुणाः अत्र दर्श्यन्ते। अतः एव उक्तं मेघे मागे गतं वयः, अर्थात् माघकाव्य पठनेन एव सर्वं परिपूर्णं जातम्। अस्य तात्पर्यम् एतत् अस्ति यत् कालिदास काव्ये अंतर्गत उपमा, पार्वेः कवि अंतर्गत अर्थगौरवं, दण्डी काव्य अंतर्गत पदलालित्यस्य प्रधानता, परम् अत्र माघकाव्ये एता सर्वाः विशेषता समन्वयरूपेण स्पष्टं प्रतीयते। अत्र उपमाया विषये एवमेव कथयितुं शक्यते यत् संस्कृतसाहित्ये कालिदासस्य उपमाः सर्वाधिक ख्याति प्राप्ता अस्ति। तथापि माघकाव्यस्य उपमायां तुलनानुसारेण कुत्रापि न्यूनतां न दृष्टिपथम् आयाति। यत्र कालिदासः शेषपुष्पाधिकशो कुमार्यं बहु तदीयोतिमे वितर्कः, तथा च कला च कान्ति मत्कलावत् त्वम् अस्य लोकस्य च नेत्रकौमुदी इत्यादिषु पद्येषु पाठकान् आकर्षणं जनयति। तथैव अरस्तु किञ्चित् परिवृत्तधैर्य चन्द्रोदयारम्भ इवाम्बुरासि इत्यादि उपमाप्रयोगेषु स्वाभाविकता एव प्रस्तौति। माघकाव्य अंतर्गत ददान अम्बोरुहकेसरद्युति जटा शरत चंद्रमरीचि रोषिणः विपाकपिंगा तुयिनस्थलीरुहो धराधरेन्द्रं व्रतति ततिरिव एवं च कुतेन नागेन्द्रमिवेन्द्रवाहनं नारदवर्णने इत्यादिषु उपमाप्रयोगेषु अपि किमपि न्यूनता आकर्षकतां च अनुपमम् एव वर्तते। एवमेव यत्र कालिदास श्रुतेरिवार्थ स्मृतिरित्यन्वगच्छत् इत्यादि शास्त्र उपमाः प्रस्तौति, तथैव माघ अपि शास्त्रीय उपमायां प्रदाने प्रस्तुतीकरणे सिद्धहस्तताः एवमेव प्रस्तुतम्। अनुत्सूत्रपदन्यासा सद्वृत्तिस्सनिबन्धना शब्दविद्येव नो भाति राजनीतिरपस्पशा। माघेन कालिदास इव
कमनीय शास्त्रीय उपमायाम् अतिरिक्तं दार्शनिक उपमाः अपि प्रस्तुताः। यथा अस्मिन् श्लोके सर्वकार्यशरीरेषु मुक्त्वा अङ्गस्कन्धपञ्चकं सोगतानामिव मान्यो नास्ति मंत्रो मयीभृताम्। एवमेव उदाहरणरूपेण माघस्य उपमाः अतीव ललिताः दृष्टिगोचरा भवति। यथा अस्मिन् श्लोके स्वयं कृतप्रसादस्य तस्यानो भानुमानिव समयावधिम् अप्राप्य नान्तायालम्बवानपि। उक्त विवरणानुसारेण एतत् कथनं सर्वाधिकम् उचितं प्रतीयते यत् कालिदासस्य उपमाः शास्त्रीयाः साहित्यिकाः च उभौ अपि स्थितिषु सहज समाविष्टा अभवत्। परम् अत्र अस्य महाकवे उपमा पाण्डित्य प्रतिभा पर्याप्त बौद्धिक श्रमेण सुसज्जिताः मनोरमाः हार्दिकी अनुभूत्याः अभिभूताः दर्शकान् आवर्जयति। माघ उपमासु विशिष्ट आवश्यकता विशिष्टस्थानं प्रदानस्य एष एव मूलकारणम् अस्ति। माघस्य अर्थगौरवं विषये अपि महाकवि भारवी किरातार्जुनीय काव्यस्य अर्थगौरवं प्रसिद्धं। गागर में सागर भरना, सतसैया के दोहरे, जो नाविक के तीर, देखन में छोटे लगे घाव करे गंभीर। अर्थात अस्य महाकवि भारवे किरातार्जुनीयम अंतर्गत सूक्ति सौंदर्यम अर्थगौरव दृष्ट्या अतीव लालित्यपूर्णम् अस्ति। तथापि अत्र माघकाव्ये अपि माघेन अर्थगौरवम् अत्यधिक चमत्कृत प्रोडोक्ति अनुसारेण यत्र तत्र प्रस्तुतं। यथा एषु श्लोकेषु द्रष्टव्यं। बुद्धिशास्त्र प्रकृति अंगो घनसंवृति कंचुक चारेक्षणो दूतमुख पुरुष कूपी पार्थिव अनिर्लोडित कार्यस्य वाग्जालं वाग्मिनो वृथा निमित्ताद् अपराधात् देशोर्धनुष्कस्यैव बल्गितं तदेव रूपं रमणीयताया क्षणे क्षणे यन्नवतामुपेति तदेव रूपं रमणीयताया अनुहुं कुरुते गणध्वनिं नहि गोमायुरुतानि केसरी। आसु सूक्तिषु अर्थान्तरन्यासस्य रमणीय उपस्थापनां कृत्वा माघेन प्रभावोत्पादक अर्थगौरवस्य निर्दर्शनं कृतम्। एवमेव महीयांस प्रकृत्यामितभाषिण समानाधिकरण्यं हि तेजतिमर्यो कुत समय एव करोति बलाबलं भ्रान्तिबाजी भवति क्व विवेक इत्यादिषु शतसु सूक्तिषु माघकाव्ये अर्थगौरवं स्वयमेव पाठकं दृष्टिपथं समायाति। एता सूक्तयः भारवी सूक्तिषु इव व्यावहारिक पक्षस्य पोषणं करोति एव सैद्धान्तिक पक्षमपि प्रबलरूपेण पाठकानां समक्षे प्रस्तौति इति। अर्थगौरवं
महाकवि माघस्य पदलालित्य विषये अपि यद्यपि माघात् पूर्वं कालिदास, कुमारदास एवं अन्येषु कविषु अन्यानां कवीनाम् अपि काव्येषु पदलालित्यस्य सहजा अनुभूतिर्भवति, तथापि तत्र पदलालित्यस्य अलङ्कृतकाव्यशैली अङ्गरूपेण काव्योचिता कलात्मकताया प्रदर्शकः नैव भवति। परं माघ एव एकमात्रम् एतादृशः कविः आसन् येन दण्डिनः पदलालित्यस्य तुल्याः कोट्ये पदलालित्यस्य काव्यकलाया उत्कृष्टताया प्रदर्शनं करणाय प्रमुख उद्देश्येन स्वपद्यकाव्यम् उपस्थापितम्। वीररसस्य अस्मिन् महाकाव्ये अङ्गरूपेण शृङ्गाररसस्य छटा अपि यत्र तत्र पदलालित्य माध्यमेन अनुप्रास यमक श्लेषादि शब्दालङ्कारेषु माध्यमेषु अत्र प्रस्तुतम्। यः स्वतः एव अभूतपूर्व माधुर्यं गुणं पाठकान् द्रवीभूतः करोति। मधुरया मधुबोधित माधवी मधुसमृद्धि समेदित मेधया मधुकरांगनया मुहुरुन्मद ध्वनिव्रता निभृताक्षरमुज्जगै। माघ काव्ये पदलालित्य अनेकेषु स्थलेषु गौडीरीत्याः तथा च वैदर्भीरीत्या तुल्याः कोमलताया दर्शनं भवति। अनुप्रासकारणात् नादात्मक सौन्दर्यं माघकवितायां संगीतात्मकता गेयतायाः संक्रमणं करोति प्रस्तौति। कोमलकान्तपदावल्याः सरसतायाः संचारकारकः एकः श्लोकः पश्यन्तु भवन्तः यमक माध्यमेन यमक अलङ्कारेण एव। नवपलाश वनं पुर स्फुटपरागत पंकजं मृदुलतान्तमलोकयत् ससुरभिं सुमनोहरे। नवपलाश वनं पुर स्फुटपरागत पंकजं मृदुलतान्तमलोकयत् ससुरभिं सुमनोहरे। माघस्य पदलालित्ये कलात्मकताया कृत्रिमताया अलङ्कृत काव्यशैल्याः कारणात् पर्याप्तं शाब्दिकक्रीडाया समावेशः प्रतीयते। शब्दविन्यासैः सह भावानां नवोन्मेषः पाठकानाम् अन्तःपटलं मनस्तलं हृदयपटलम् आह्लादयति। माघकाव्ये पदलालित्य कुत्र कुत्र तु क्वापि तु अत्यधिक स्फीतः मृषणः भवति जातं वा। अस्य उदाहरणम् अस्मिन् श्लोके पश्यन्तु भवन्तः। यथा वदनसौरभलोभपरिभ्रमात् भ्रमरसंभ्रमसंभृतशोभया चलितया विदते कलमेखला कलकलोलकलोलदृशान्यया। एवमेव येषु श्लोकेषु महाकवि माघस्य पदलालित्यं दण्डिना अपि तुलनादृष्ट्याः अतीव हृद्यम् उपमाया चमत्कारं तु अतीव आह्लादकम् अर्थगौरवविषये तु जनमानस
तलेः सर्वातिशायी वर्तते। अत एव विद्वांसः विस्तरेण प्रसन्नेन चेतसा गीयते यत् मुहुर्मुहुर्गीयते। उपमा कालिदासस्य भारवेऽर्थगौरवम् दण्डेन पदलालित्यं मार्गे सन्ति त्रयो गुणा। एवमेव मया भवतां समक्षे महाकवि मार्गस्य परिचयः, अस्य स्थितिकाल, अस्य रचनाया संक्षिप्तपरिचयं, तदनन्तरे अस्य महाकवि मार्गे सन्ति त्रयो गुणाः अस्याः सूक्तेः विशदेन आशय भावार्थ भवतां समक्षे प्रस्तुतम्। भवन्तः सर्वे वारं वारम् अवलोकयन्तु, पश्यन्तु, स्मरन्तु, लिखन्तु च। एषः भवतां परीक्षायाम् अतीव उपयोगी भविष्यति इति मे सम्मतिः। जयतु भारतं, जयतु संस्कृतं, भवेन् सर्वेषां मङ्गलम्।